हरि ओं श्री गुरुभ्यो नमः। श्री सीतालक्ष्मण भरत शत्रुघ्न हनुमत समेत श्रीरामचंद्र स्वामिने नमः। श्रीमद् वाल्मीकि रामायणं सुंदरकांडं षष्ठितम सर्ग अंगदवाक्यम्। तस्य तद्वचनं चित्वा वाली सूनूरभाषत जाम्बवत् प्रमुखान् सर्वान् अनुज्ञाप्य महाहरीन् अस्मिन्नेवं गदे कार्ये भवतां च निवेदिते नायं स्म सह वैदेह्या दुष्टं नो पार्थिवात्मजो आमेकोऽपि पर्याप्तः स राक्षसगणां पुरीं तां लङ्कां तरसा हन्तुं रावणं च महाबलं किं पुनः सहितो वीरैर्बलवद्भिः कृतात्मभिः कृतास्त्रैः प्लवगैः शूरैर्भवद्भिर्विजयैषिभिः अहं तु रावणं युद्धे ससैन्यं सपुरःसरं सह पुत्रं वधिष्यामि सहोदरयुधं युधि ब्राह्मैन्द्रं च रौद्रं च वायव्यं वारुणं तथा यदि शक्रजितोऽस्त्राणि दुर्निरीक्षाणि संयुगे तान्यहं विधमिष्यामि निहनिष्यामि राक्षसान् भवताम् अनुज्ञातो विक्रमो मे ऋणन्थितम् मया तुला विशिष्टा हि शैलवृष्टिर्निरन्तरा देवानभिरणे हन्यात् किं पुनस्तान् निशाचरान् सागरोऽप्यधियाद्वेलां मन्दरा प्रचलेदपि न जाम्बवन्तं समरे कम्बयेदरिवाहिनी सर्वराक्षससङ्घानां राक्षसाये च पूर्वगाः अलमेघो विनाशाय वीरो वायुसुतः कपिः पनसस्योरुवेगेन नीलस्य च महात्मनः मन्दरोऽप्यवशीर्येत किं पुनर्युधिराक्षसाः सदेवासुरयक्षेषु गन्धर्वोरगपक्षिषु मैन्दस्य प्रतियोद्धारं संसदा दिविदस्य अश्युपुत्रो महाभागा एदो प्लवगसत्तमो एतयो प्रतियोद्धारं न पश्यामि रणाजिरे पितामहवरोऽसेकात् परमं दत्तमास्तिदो अमृतप्राशिना वेदो सर्ववानरसत्तमो अश्विनोर्माननार्थं हि सर्वलोकपितामहः सर्वावत्यत्वमधुरम् अनयोर्दत्तवान् पुरा वरोऽसेकेन मुक्तो च प्रमथ्यमहदिं चमुं सुराणाममृतं वीरो पीतबन्धो प्लवङ्गमो एतावेव हि संक्रुद्धो स वाजिरथकुञ्जरां लङ्कां नाशयितुं शक्तो सर्वे तिष्ठन्तु वानराः अयुक्तं तु विना देवीं दृष्टवद्भिश्च वानराः समीपं गन्तुमस्माभिः राघवस्य महात्मनः दृष्ट्वा देवी न चानीदाम् इति तत्र निवेदनम् अयुक्तमिव पश्यामि भवद्भिः ध्यातविक्रमैः न हि न प्रवने कश्चिन्नापि कश्चित् पराक्रमे तुल्यसामरदैत्येषु लोकेषु हरिसत्तमाः तेषेवं हतवीरेषु राक्षसेषु हनूमदा किमन्यतत्र कर्तव्यं गृहीत्वा यामजानकीं तमेवं कृतसङ्कल्पं जाम्बवान् हरिसत्तमः उवाच परमप्रीतो वाक्यमर्थवदर्थवीत् न तावदेषामतिरक्षमाणो यथा भवन् पश्यति राजपुत्रा यथा तु रामस्य मतिर्निविष्टा
തഥാ ഭവൻ പശ്യതു കാര്യസിദ്ധിം. ഇതി ശ്രീമദ് രാമായണേ സുന്ദരകാണ്ഡേ ഷഷ്ടിതമഃ സർഗഃ. ഹരേ രാമ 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 ഹരേ ഹരേ, ഹരേ കൃഷ്ണ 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 ഹരേ ഹരേ. സർവം ശ്രീകൃഷ്ണാർപ്പണമസ്തു.